श्रीलेखरञ्जनकृतं श्रीमहागौरीस्तोत्रम् ध्यानम्। श्वेतवर्णां शशिधरकान्तिं चतुर्भुजां वृषारूढां त्रिशूलडमरुधारिणीं करुणामृतवर्षिणीं शुभ्रवस्त्रपरिधानां सर्वालङ्कारभूषितां महागौरी महाशान्तां ध्यानामि हृदि सदा। नमामि त्वां महागौरि शुद्धसत्त्वस्वरूपिणीं लेखरञ्जनवन्दितां त्वां भक्तानुग्रहकारिणीं श्वेतचन्द्रप्रभां देवीं श्वेतपद्मासनोपरि शिवां शान्तान्न जगद्धात्रीं नमामि वरदां सदा। त्रिशूलडमरुहस्तां च वृषारूढां दयामयीं तपःपूतां महाशक्तिं नमामि पापनाशिनीं सर्वालङ्कारशोभाढ्यां सर्वसौभाग्यदायिनीं भुक्तिमुक्तिप्रदां देवीं महागौरीं नमाम्यहम्। कष्टदारिद्र्यशमनी रोगशोकविनाशिनीं भक्तवत्सलतां देवीं लेखरञ्जनपूजितां सिद्धविद्याप्रदां नित्यं सौम्यरूपं मनोहरं संसारसागरतारिणीं वन्दे त्वां शिववल्लभाम्। फलश्रुति यः पठेत् श्रद्धया नित्यं महागौर्यास्तवं शुभं तस्य पापं क्षयं याति सर्वसौख्यं प्रजायते। अष्टम्यां विशेषतः भक्त्या यः सम्यक् पूजयेत् नरः तस्य दारिद्र्यनाशः स्यात् सौभाग्यं वर्धते ध्रुवम्। बुद्ध्यार्थी लभते विद्यां धनार्थी लभते धनम् पुत्रार्थी लभते पुत्रान् मोक्षार्थी मोक्षमाप्नुयात् इति श्रीले